एकनवतितमं दशकं 91 भक्ति महत्वम्। श्रीकृष्ण त्वत्पदोपासनम् अभयतमं बद्धमिथ्यार्थदृष्टेः मर्त्यस्यार्थस्य मन्ये व्यपसरति भयं येन सर्वात्मनैव यत्तावत् त्वत्प्रणीतान् इह भजन विधीन् आस्थितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहचित् देवदेवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वद्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापीह श्वपाकः त्वयि निहितमनः कर्म वागिन्द्रियार्थ प्राणो विश्वं पुनीते न तु विमुखमनाः त्वत्पदाद् विप्रवर्यः भीतिर्नाम द्वितीयात् भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथा शक्तिबुद्ध्या निरुन्ध्याम् माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायाधिनाथं तन्त्वां भक्त्या महत्या सततमनुभजन् ईशभीतिं विजह्याम् भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्ये पुण्यभाजां श्रियैव जगति श्रीमतां सङ्गमेन तत्सङ्गो देव भूयात् मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैः भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तौ अधिकबहुमतिः जन्मकर्माणि भूयो गायन् क्षेमाणि नामान् यपि तदुभयतः प्रधृतं प्रधृतात्मा उद्यद्दासः कदाचित् कुहचिदपि रुदन् क्वापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन् अयि कुरु करुणां लोकबाह्यश्चरेयम् भूतान्येतानि भूतात्मकमपि सकलं पक्षिमत्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रुनपि अमितमतिः त्वन्मया ज्ञानमानि त्वत्सेवायां हि सिद्ध्येत् मम तव कृपया भक्तिदाढ्र्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् शुत्रुडाद्यैः भवसरणिभवैः त्वन्निलीनाशयत्वात् चिन्ता सातत्यशाली निमिषलवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेष्टतुष्टि व्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्त्वन्नखेन्दोः अधिकशिशिरितेन आत्मना सञ्चरेयम् भूतेष्वेषु त्वदैक्यस्मृति समधिगतौ नाधिकरोऽधुना चेत् त्वत्प्रेम त्वत्कमैत्री जडमतिषु कृपा द्वित्सु भूयादुपेक्षा अर्चायां वा समर्चया कुतुकमुरतर श्रद्धया वर्धतां मे त्वत्संसेवी तथापि धृतमुपलभते भक्तलोकोत्तमत्वम्
आवृत्य त्वत्स्वरूपं क्षितिजलमरुदाध्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावली विविशगतीन् दुःखजाले क्षिपन्ति त्वन्मायामाभिभून्माम् अयि भुवनपते कल्पते तत्प्रशान्त्यै त्वत्पादे भक्तिरेवेत्यवददयि विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुषु अलमुदितविवेकोऽहमाचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथाद्युद्भवद्भक्तिभूमा मायामेनां तरेत्वा परमसुखमये त्वत्पदे मोदिता ह्ये तस्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान्। ॐ श्री हरे नमः। सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते।